प्रार्थनां करोतु कोऽपि कृपया। करोमि। अस्तु। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरि ओम्। श्री गुरुभ्यो नमः। हरि ओम्। नमस्ते पुनरेकवारं। तर्हि प्रश्नः मम स्क्रीन् शेर् करोमि एकनिमिषम्। स्क्रीन् दृश्यते खलु? आम्। तर्हि अत्र एकवारं यदि अष्टाध्याय्यां पश्यन्ति चेत् तत्र कः धातुः वदतु एकवारं प्रश्नस्य विषये। उदतिष्ठतम् इति किं रूपम् इति प्रश्नः आसीत् खलु? अत्र लिखामि। स्था धातुः। उत्तमम् उत्तमम्। रूपम् आसीत् उदतिष्ठतम् इति। अस्य विषये प्रश्नः खलु? उदतिष्ठतं न तु तिष्ठतं। तिष्ठतम् एतादृशं रूपं वा गोकुल महोदय? आम् आम् आम्। तर्हि अस्य विषये एतत् रूपं दृष्ट्वा अस्माकं मनसि किं किं जायते? उत् इति उपसर्गः। तस्य विषये ऊहां तु कर्तुं शक्नुमः अवश्यमेव खलु। उत् इति। तदनन्तरं तिष्ठतम् इति किमपि दृश्यते अत्र। उत् इत्यस्मात् परं मध्ये अकारः अपि अस्ति खलु अत्र। उदतिष्ठतम् इति। तर्हि उत् इत्यस्य रूपस्य विभजनं कुर्मः तर्हि किं भवति? उत् अतिष्ठतम् इति स्पष्टता भवति। तकारस्य दकारः जातः अत्र सन्धिं भूत्वा, किन्तु अत्र पृथक्तया रूप पदद्वयम् उद् अतिष्ठतम्। तर्हि क्रियापदस्य रूपस्य पूर्वं यत्र अकारः दृश्यते तत्र अस्माकं किं किं वक्तुं शक्नुमः? अस्माभिः किं तत्र अवगमनं भवति? अस्माभिः लङ्गलकारः खलु। लङ्गलकारस्यापि ज्ञानं जातं तत्र। कः लकारः? भूतकाल। भूतकालः लङ्गलकारः। तदपि स्पष्टम्। अन्ते प्रत्ययः कः अस्ति अत्र? तम् इति। तं कुत्र भवति? रूपेषु तां तं त इति प्रत्ययत्रयं कुत्र आगच्छति इति एकवारम् अहं प्रायः मध्यमपुरुष मध्यमपुरुष द्विवचनं। प्रथमपुरुष द्विवचनं तां भवति। मध्यमपुरुष बहुवचनं त भवति। तां तं त इति पैटर्न सर्वत्र दृश्यते। उदाहरणं दर्शयामि अत्र। उदाहरणार्थं स्था धातु एव पश्यन्तु। न केवलं लङ्गलकारेषु विधिलङ्ग तथैव प्रायः लोटस्य अपि लोटः अपि अत्र पश्यन्तु। स्था इत्यस्य लोट्लकारः तिष्ठतां तिष्ठतं तिष्ठत। लङ्गलकार लकारः अतिष्ठताम् अतिष्ठतम् अतिष्ठत। दृश्यते खलु। तथैव विधिलिङ्गलकारः तिष्ठेतां तिष्ठेतं तिष्ठेत। तर्हि अन्ते तां तं त एते प्रत्ययाः लोट् लङ् विधिलिङ्गलकारेषु त्रिषु अपि लकारेषु प्रथमपुरुष द्विवचन मध्यमपुरुष द्विवचन मध्यमपुरुष बहुवचन इत्येषु स्थानेषु तां तं त एते एव प्रत्ययाः सर्वत्र दृश्यन्ते। स्पष्टं पैटर्न अस्ति खलु। तर्हि तम् इति मध्ये अन्ते अस्ति चेत् एतत् स्पष्टं भवति एतद् रूपं मध्यमपुरुष द्विवचन। तदनन्तरं प्रश्नः उदेति अयम् एतद् रूपम् इदं रूपं मध्यमपुरुष द्विवचनं तु अस्ति, किन्तु लकारः लोट् अस्ति वा लङ् अस्ति वा विधिलिङ्ग अस्ति इति अन्यः प्रश्नः। तत्र किं? यदि
रूपस्य पूर्वम् अकारः अस्ति चेत् लङ्लकारः। रूपस्य मध्ये एकारः दृश्यते, विधिलिङ्गलकारेषु सर्वत्र एकारः अस्ति खलु, तिष्ठेत तिष्ठेताम् एतादृशं मध्ये एकारः दृश्यते चेत् अहम् ऊहां कर्तुं शक्नुमः, गेस् कर्तुं शक्नुमः, विधिलिङ्गलकारः। मध्ये एकारः नास्ति, पूर्वम् अकारः अपि नास्ति चेत् प्रायः लोट्लकारः इति। सर्वत्र एतावदेव प्रक्रिया इति न वदामि, किन्तु प्रायः पैटर्न रूपेण इति चिन्तयितुं शक्नुमः। स्पष्टम्? तर्हि अतिष्ठतं कीदृशं रूपं? मध्यमपुरुष द्विवचन लङ्लकार रूपं। तस्मात् पूर्वं यदि उत् इति उपसर्ग अस्ति चेत् तकारस्य केनचित् सन्धिं भूत्वा उद् इति भवति, रूपं सिद्धति उदतिष्ठतम्। उद् अतिष्ठतं मिलित्वा उदतिष्ठतम्। स्पष्टम्? स्पष्टम्। अन्यः प्रश्नः? शब्दमञ्जरी page 112 in Langlakara, the Madhyama Purush Ekvachana is given as sa with halant. शब्दमञ्जर्यां Which page again? 112. शब्दमञ्जरी कुत्र अस्ति मम समीपे? Mm-hmm. 112. शब्दमञ्जरी Sir, you are saying sir. Yeah, halant. Yeah, you are saying sir, and this is Parasmipad, right? Yeah. But एतदेव In the अस्मिन् स्क्रीन् मध्ये वा कुत्रचित् अन्यत्र? 112. First हा, conjugation. No, अत्र नास्ति. अग्रे वा? अग्रे नास्ति. Back. हा, तस्मात् पूर्वम् अत्र वा? अत्र अत्र. हा, तर्हि कः प्रश्नः? लङ्लकार मध्यमपुरुष एकवचन. हा, अत्र स हलन्त दृश्यते, किन्तु सत्यं। लङ्लकार मध्यमपुरुष एकवचनं स दृश्यते, सत्यं। तर्हि कः प्रश्नः? when the word forms in dhatu ashtadhyayi, it doesn't have sa, it has something else there. What does it have? Visarga. विसर्ग। It takes a visarga. यत्र कुत्र स अस्ति अन्ते, संस्कृतभाषायां कुत्रापि पदस्य अन्ते सकारः नास्ति। संस्कृतभाषायां कुत्रापि पदस्य अन्ते सकारः नास्ति। चिन्तयन्तु, अस्ति वा किंचित् पदं यत्र पदस्य अन्ते सकारः अस्ति? सकारः अस्ति चेत् तस्य विसर्गः भवति। स्पष्टम्? हा, तर्हि रूपेषु किं दृश्यते अत्र? अतिष्ठः। तर्हि अतिष्ठः तस्य पूर्वं किम् आसीत्? सकारः आसीत्। यदि प्रक्रियां द्रष्टुम् इच्छन्ति चेत् अत्र दर्शयामि एकवारम्। अत्र नास्ति इदानीम्। अस्तु, किमर्थं नास्ति? नास्ति तर्हि अस्तु। तर्हि पूर्वं सकारः इत्येव चिन्तयामः। स्पष्टं वा? अन्यः प्रश्नः? अत्रापि सकारः तथैव अन्यत्र कुत्र अस्ति सकारः? अत्र अत्रापि तस् तः इति दत्तमस्ति, तस्य पूर्वं रूपं तस् इति अस्ति। तस्, अत्र थस्, अत्र वस्, मस्। एतेषां प्रत्ययानां मूलरूपं भिन्नमस्ति, तस् इति अस्ति अत्र। तथैव अत्रापि थास्, थास् इति अस्ति, तत्र सकारस्य विसर्गः। अन्यत् उदाहरणं चिन्तयामः चेत् सुबन्तानां मनः इति रूपं वयं जानीमः। तस्य प्रातिपदिकं किम्? मनस्। मनस्। तस्य तत्र अन्यत् एकं सकारः आगच्छति, तत्रापि I think this is not a good example for you. I think let's just take Rama. Rama इति पदं राम इति अस्ति खलु, तत्र प्रातिपदिकं किम्? राम। न केवलं राम, राम, राम इति प्रातिपदिकं। तस्य प्रथम
प्रथमा विभक्ति एकवचनेषु किं भवति? स इति प्रत्ययः आगच्छति। स प्रत्ययः आगत्वा रामस् भवति, तस्य रूपं भवति रामः इति प्रक्रिया अस्ति। प्रत्ययः सकारः अस्ति तत्र। तथा एव सुबन्त इति वदामः खलु। सुबन्तः इति पदं श्रुतं वा सर्वैः? सुबन्त इत्युक्ते किं? सुप् अन्ते यस्य सः, सुप् अन्ते अस्ति। तर्हि सुप् इत्युक्ते किम्? अत्र बहवः प्रत्ययाः सन्ति। तत्र प्रथमः प्रत्ययः सकारः अस्ति। तर्हि राम प्रातिपदिकं, स प्रत्ययः प्रथमा विभक्ति एकवचन प्रत्ययः स, तस्मात् कारणात् रामः। तर्हि एतत् सर्वे स्मरन्तु, संस्कृतभाषायां कुत्रापि पदस्य अन्ते सकारः नास्ति। You can think about it. Is there any word in Sanskritam where ending letter is sakara? Nasti eva. Tatra sarvatra visarga bhavati. Astu. Anya prashna? बहु उत्तमम्। एतादृशमेव अवलोकनं भवतु। This is very very good way of inquiry and questioning and remembering. Agre Anish. So, if Ram, where did Sa come, right? I mean, all the transformations we don't see Sa anywhere. So, the Moola Rupa, Pratipadikam of is Rama, right? Then, where did the transformation happen? Where does See, Sa come? all those 7 vibhaktis and 3 forms we saw, right? So what is the process behind that? If you think about it, they all start with one pratipadikam. I think over here he might have given a table. I'm just looking. We are not getting into the Vyakarana part, but you should generally understand. Okay, here it is. So at the very beginning, which page? Page 8 in my book. Do you have it? Page 8 or 7, wherever. Yeah, Everyone found it? Huh? Does anyone not have it? So this is in this one. I don't know how to change it. You found it. Okay. We got it. You got it, right? So is there a way to turn this page? Orientation. We can see it, right? This one. We have the book. Supratyaya. The supratyaya iti dattamasti. Supratyaya ityukte kim? Vibhakti वचनानुगुणं कः प्रत्ययः योजनीयः इति प्रश्नः। प्रथमा विभक्तौ स औ अस्, संबोधने स औ अस् एव। द्वितीया विभक्तौ अम् औ अस्, सप्तमी विभक्त्याम् इ ओस् सु। वयं वदामः खलु षष्ठी बहुवचनरूपेषु सर्वत्र अन्ते आम् इति अस्ति, नाम् इति अस्ति, आम् इति दृश्यते। तृतीया विभक्ति चिन्तयतु। एकनिमिषम्, अन्यत् उदाहरणं ददामि। तृतीया विभक्तिः मुनिः। मुनि इत्यस्य तृतीया विभक्ति बहुवचनरूपं किमस्ति? मुनिः, कविः, मुनेः। बहुवचनं तृतीया विभक्तिः। स्मरन्ति वा? मुनिभिः। गुरुः अस्तु, गुरुः चिन्तयन्तु। गुरुभिः, हरिभिः, तावदेव खलु। हरि भवतु, मुनि भवतु। अत्र दर्शयामि सर्वे एकवारम्। अत्र पश्यन्तु, हरिः अस्ति खलु। स्क्रीन् दृश्यते वा? हरिः, हरि, हरयः इति वयं जानीमः। हरिं, हरि, हरीन्, हरिणा, हरिभ्यां, हरिभिः अस्ति अत्र। तथैव चतुर्थी बहुवचनं किं भवति? हरिभ्यः। पंचमी बहुवचनं हरिभ्यः। अत्र अन्ते किमस्ति? भिः, भ्यः, भ्यः। तथैव गुरुः इत्यस्यापि तावदेव। गुरुभिः, गुरुभ्यः, गुरुभ्यः। दातृ, पितृ, पितृभिः, पितृभ्यः, पितृभ्यः। एतानि रूपाणि वयं जानीमः। स्पष्टम्? तस्य मूलप्रत्ययः कः इति प्रश्ने सति अत्र पश्यन्तु। तृतीया बहुवचनं किमस्ति? भिस्। भिस् इति प्रत्ययः। भिः। चतुर्थी बहुवचनं भ्यस्। पंचमी बहुवचनं भ्यस्।
तृतीया चतुर्थी पंचमी द्विवचनं भ्याम, रामभ्यां मुनिभ्यां गुरुभ्यां भ्यां भ्यां भ्यां। स्पष्टं? तर्हि प्रत्येकस्य पदस्य सप्तसु विभक्तिषु यानि रूपाणि अस्माभिः पठितानि, यानि रूपाणि दृश्यन्ते, तत्र प्रातिपदिकं गृहीत्वा कस्य प्रत्ययस्य योजनं करणीयम् इति अत्र दृश्यते। तत्र प्रथमा विभक्ति एकवचन प्रत्ययः स, केवलं स, सकारः। तस्मात् कारणात् राम प्रातिपदिकं रामस्, सकारस्य विसर्गः रामः इति प्रक्रिया अस्ति। तस्य इदानीमेव चिन्ता मास्तु, किन्तु एकवारम् अस्य ज्ञानं भवति चेत् अनन्तरं सौकर्यं भवति। प्रश्नः? This is not only for pulling, right? This is applicable to all. This is applicable to all. Now what happens is, this is the base. Now based upon linga, based upon pratipadikam, what it is ending with, these pratyas themselves go through some transformation at the beginning. Okay, like for example, Rama doesn't become Ramabihi, it becomes Ramaihi. Correct? We don't say Ramabihi, Ramaihi. Now why did Bhis did not come, Ramabihi did not happen, Ramaihi happened? Because Rama is Pullinga Akaranta. Pullinga Akaranta, if it is there, then Bhis becomes something else, ice. Bhis becomes ice by a certain sutra. But this is the base, this is the foundation. This will apply to majority of them, and where there are exceptions, Panini has given sutram, like if it is Akaranta Pullinga, then instead of Bhis, you should use ice. Okay. So Shashti also, Shashti Rama is Ramasya. There is a sutram there. Correct. Also changed. Correct. And also Ramanam. Instead of Ramam, it becomes Ramanam. Yeah. Right? There is a Nakara that comes in. Yeah, Ref. No, Nakara. Nakara agachati. Okay. Because it is ending with A, it becomes Ramanam. Hari becomes Harinam. But if you take other Halant Padam, like Suranam, Bhavanta, Bhavan, Bhavatam, the ending is only Am. Okay. But because Rama, Hari, these end with Swaraha, Nakara comes in. Harinam, Guru Nam, Rama Nam. So those exceptions are called out. Clear? I mean, just a general idea. There's obviously a lot more. This itself is a topic that could take like 6 months. But that's more Vyakarana path. We have to decide at some point of time whether we want to go to the Vyakarana or Bhasha. We're still exploring the language. Okay. But this is clear generally. Sa becomes Visarga. That was my intent here. Anya Prashna? And yeah, and E in the Vidiling, there is the Dirga E, right? Doesn't make a difference. It doesn't make a difference. It doesn't make a difference. Either it is Raswa or Dirga. Correct. From a Sandhi perspective, it doesn't make a difference. There are other cases where it does. That's what I was saying. Like in Shabda Manjari, he has given a little bit different than what classical other works provide. But for us, you can consider it as Raswa or Dirga Ikara. The process is same. Yes. It ends up becoming Ekara. Ekara, yeah. Uttamam. So I think you're recognizing the patterns behind this. That's really nice. It's about time. It's about time, yes. Initially, the message we gave, Samskritam Sulabham. No. That is just to drag you in. And then once you get in and you hook to it, and you suddenly realize, man, this is crazy. Is the timeshare condo salesmanship. All right. Then you once you come in, you have a lot of bills to pay. Yeah. Very well. Anything else? Anya Prashna? So, what else? So Sakarmaka and Akarmaka, right? I think it's also included in this. So the Dvikarmaka, can it also be rewritten in the Sakarmaka form? Dvikarmaka, can it also be written in Sakarmaka form? Meaning?
meaning if you take the second, so bhikshukah dhanikam dhanam yachati. So if you say bhikshukah dhanam yachati, is that right? भिक्षुकः किं करोति? Dhanikam dhanam yachati. धनिकं धनं याचते, I think, right? और याचती, याचते, I think. Yachati, yachati लिखा है यहाँ पे. अच्छा, कौन सी बुक में है वो? ये तो और बुक भाषा प्रवेश पेज 129. या याचती is that is it? Okay, let me. याचती, I think it is. उभयपदी अस्ति. उत्तमम्. अस्तु अस्तु. So no problem. Can you either way, either one. Yep. Normally I have seen this form. याचती is उत्तमम्. याचती, तर्हि अत्र कः प्रश्नः? So if you change the sentence to bhikshukah dhanam yachati, is that also right, isn't it? If we remove this one, yeah, but then you're dropping something from the sentence, right? Do these two sentences mean the same thing? Atra vakyadvayam prathama vakyasya arthah ekah dvitiyasya भिन्नः अर्थः. भेदः कः अस्ति अत्र? He's asking from the rich man. The second one, yeah. He's just asking. But in both cases he's asking. Right. तर्हि कः प्रश्नः अत्र? So this one, the second sentence then becomes a sakarmaka sentence. अत्रापि सकर्मकः एव खलु? द्विकर्मकः नास्ति इति भवतः अभिप्रायः वा? No, the first sentence is dvikarmaka. When you change the second karma, the second sentence becomes a sakarmaka. Is that right? एतावत् लिखामि चेत् किं भवति वदतु? अत्र दोषः अस्ति वा? कर्मपद नास्ति. कर्मपद नास्ति. दोषः नास्ति. वाक्ये तु दोषः नास्ति खलु? भिक्षुकः याचति. तर्हि अत्र याच धातु अकर्मकः भवति वा? याच धातु द्विकर्मकः. धातुः तु द्विकर्मकः एव. अत्र प्रयोगे कर्मपदस्य किमपि योजना विवक्षा नास्ति. वाक्ये कर्मपदस्य विवक्षा इत्युक्ते there is no desire by the writer to use कर्मपदम्. भिक्षुकः याचति, समीचीनं वाक्यं, साधुवाक्यं. किन्तु धातोः यद् मूलरूपम् अस्ति, अयं धातुः द्विकर्मकधातुः. प्रयोगे भवन्तः कर्मपदं विहाय अपि तस्य उपयोगं कर्तुं शक्नुवन्ति. नो चेत् एकमेव कर्म स्थापयित्वा अपि तस्य प्रयोगं भवितुम् अर्हति. कुत्रचित् कर्मद्वयस्य योजनमपि भवितुम् अर्हति. किन्तु धातोः यद् मूलरूपं तत्तु सर्वत्र समानमेव. प्रयोगः भिन्नः. अत्र कर्मपदं नास्ति, अत्र एकमेव कर्मपदम्, अत्र कर्मद्वयम्. Okay. So it's not that if you use yach dhatu, you have to use two karmapada. नास्ति तथा. सर्वत्र तादृशमेव. द्रश् धातु चिन्तयतु. पठ धातु. पठ धातु सकर्मकः वा द्विकर्मकः वा अकर्मकः? I think सकर्मकः. सकर्मकः. अहं पठामि. न दोषः तत्र कोऽपि. धातुः सकर्मकः अस्ति, तस्मात् कारणात् सर्वत्र कर्मपदं भवतु एव इति नियमः नास्ति. अनन्तरम् अहं वदामि, अहं रामायणं पठामि. द्वे अपि वाक्ये साधु. उत्तमः प्रश्नः. This could be a little initial, not a point of confusion, but a curious question. Like, as So I didn't understand how you can differentiate between them. No. प्रश्नः वदतु शिरीष महोदय. I am not. What is the point? What is the point? Gokul Mहोदय. What is the point? And sorry, we're missing the fundamental only. What akarma and sakarma? Something Gokul Mहोदय understood, and we all want to understand what he understood. So sakarmaka has a karma padam there, right? And akarmaka doesn't have a karma padam, right? Main difference. So when you look at a sentence,
And if you add that question, so if it's mentioned in 127 page. If you question, right, kam kam kim, and then if it returns a karma padam, then it becomes a sakarmaka sentence. If there is no karma returned, then it becomes a akarmaka sentence. That's how I understood it. Aham patami, then you'll say, kim patati, right? If they ask. Kim patami. Kim, But in this sentence, there is no answer. So the question is invalid. Right? Aham patami. Kriyapadam kim patami. Kah patati aham patami. Kim tasya uttaram nasti atra. nasti. अस्तु तर्हि वाक्यकर्मपदं नास्ति इत्येव अकर्म एव सिद्धं भवति किन्तु अन्यत् एकं चिन्तयतु पठ धातुः सकर्मकधातुः तेन किं भवति पठ धातोः यानि रूपाणि सन्ति तत्र कर्मपदं भवितुमर्हति अहं पठामि अहं रामायणं पठामि यदि धातुः अकर्मकः अस्ति यथा स्था धातुः अहं सः तिष्ठति अत्र कर्मपदं भवितुमर्हति वा न वा नास्ति किमपि स्थापयितुं न शक्नुमः सः तिष्ठति आसन्दे तिष्ठति कटे तिष्ठति भूमौ तिष्ठति इति अन्यत् अधिकरणरूपेण किमपि वक्तुं शक्नुमः सप्तमी विभक्त्याम् आधाररूपेण किमपि भवितुमर्हति नगरे तिष्ठति गृहे तिष्ठति किन्तु कर्मपदं नास्ति किमर्थं नास्ति स्था धातुः अकर्मकधातुः पठ धातुः सकर्मकधातुः तस्य अहं पठामि भवितुमर्हति अहं रामायणं पठामि भवितुमर्हति तथैव याच् धातुः द्विकर्मकमस्ति द्विकर्मकधातुः इत्युक्ते किं तत्र कर्मद्वयं भवितुमर्हति भिक्षुकः याचति कर्म नास्ति भिक्षुकः धनं याचति एकं कर्म अस्ति अत्र भिक्षुकः धनिकं धनं याचति अत्र कर्मद्वयमस्ति अयमेव विषयः तर्हि पठ धातुः सकर्मकधातुः अस्ति इत्यस्मात् कारणात् यत्र कुत्रापि पठ धातोः रूपं दृश्यते तत्र कर्म भवतु एव इति नियमः नास्ति कर्म विहाय अपि वाक्यस्य रचना भवितुम् अर्हति यथा अहं पठामि तत्र न कोऽपि दोषः स्पष्टं वा What is the example of a dosha sentence? दोष सेण्टेन्स् लैक् सः तिष्ठति अत्र कर्म यदि स्थापयामि तर्हि दोषः I cannot even put karma here, right? So if someone accidentally puts a karma, says that's a karma, then dosha. A karma ka dhatu. Karma bhavitum narati. If someone gives you a question in your exam, aham pathami, pat dhatu sakarma ka, aham pathami, dosha asti va na va? Option 1, option 2, yes or no? Dosha nasti. Nasti. Tavadiva. Spashtam? Spashtam. Anyah? अन्येषाम् अन्यैः अपि गृहपाठं कृतं वा सर्वैः कृतमिति मन्ये न कृतं वा तर्हि अस्तु करोतु कृपया गृहपाठं तेनैव स्पष्टता भवति प्रश्नाः भवेयुः प्रश्नाः भवन्ति चेदेव स्पष्टता अपि भवति खलु अस्तु अग्रे सरेम किं चिन्तयन्ति अन्ये प्रश्नाः सन्ति वा अग्रे सरेम कः अभिप्रायः सर्वेषां प्रश्नाः सन्ति वा न वा एकः प्रश्नः अस्ति क्री धातु आत्मनेपदे क्री धातु उभयपद क्री वा कृ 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 धातु कृ अयं धातु खलु अयं धातुः उभयपदी कुरुते करोति प्रथमपुरुष लट्लकार एकवचन रूपं कुरुते सः करोति तत्र न कोऽपि भेदः अर्थभेदः नास्ति भगवद्गीतायामपि कुरुते आगच्छति बहुवारं कुतश्चित्
करोति अपि अस्ति। आम्। तत्तु अत्रापि द्रष्टुं शक्नुमः। करे करोति इति उभयपदी धातुः खलु। करोति कुरुते। अयं धातुः अस्य प्रयोगः बहुवारं भवति। Action oriented people खलु वयं। तर्हि that's why they give two. If there was one more, they would have given that also. अन्यः प्रश्नः? नो चेत् अग्रे सरेम। अग्रिमः अध्यायः अस्ति 20 अध्यायः खलु। अग्रे तर्हि 19 is over, right? I think last time we touched upon it. तर्हि 20तम अध्यायस्य अत्र कर्मणि प्रयोगः. This is, I think, a new topic. Let's at least touch upon it. Let me drop it over here. Yes, airdrop. Are you hearing the sounds of the birds around? Yeah. Yes. Yes, beautiful. Right. Yeah, there it is. Okay. दृश्यते वा? कर्मणि प्रयोगः इत्यस्य विषये पूर्वमपि वयं पठितवन्तः प्रायः प्रथमस्तरे अपि तदनन्तरं द्वितीयस्तरे अपि, किन्तु अत्र आत्मनेपदी धातूनां परस्मैपदी धातूनां कर्मणि प्रयोगस्य विषये बहु किमपि वक्तव्यम् अस्ति। तस्य विषये अत्र आरम्भं कुर्मः। सामान्यतया कर्मणि प्रयोगः इत्युक्ते किम् इति वयं जानीमः एव इति मन्ये, रैट्? अहं बहुवारम् उदाहरणं दत्तवान्। मम सामान्य उदाहरणं किमस्ति? बालकः ग्रन्थं पठति, तस्य कर्मणि प्रयोगे किं भवति? बालकेन ग्रन्थं भवति वा? ग्रन्थः तदनन्तरं न पठ्यते। अत्र सामान्य प्रक्रिया तदमस्ति। पठ इति धातुः मध्ये यकारः स्थापयतु तस्मात् पूर्वम्, अनन्तरं ते इति धातुः यकारः ते इति स्थापयतु। अन्यत् किमपि धारयतु। दृश् धातुः दृश्, तस्य किं भवति? दृश्यते इति रूपम्। चलति, चल धातुः किं भवति? चलते। चलते न, चल्यते। अत्र किं? पठ्यते, चल्यते, दृश्यते। यकारस्य उच्चारणमपि स्पष्टतया भवतु तत्र। तर्हि अत्र ग्रन्थः पठ्यते इति रूपं दृष्ट्वा वयं जानीमः अत्र अन्ते एकारः अस्ति। तर्हि अन्ते एकारः अस्ति चेत् अस्य रूपपरिवर्तनानि आत्मनेपदधातूनां यथा भवति तथा भवति अत्र। उदाहरणार्थं यदि कर्मणि प्रयोगे विशेषः किमस्ति? अस्माकं प्राधान्यं कस्य अस्ति? प्राधान्यम् इत्युक्ते इम्पोर्टेन्स्। कर्तरि प्रयोगे प्राधान्यं कस्य? कर्तुः। षष्ठी विभक्ति किं भवति कर्ता इत्यस्य? कर्तुः। यथा पिता इत्यस्य किं? पितुः नाम किं? कर्ता कर्तुः। कर्म षष्ठी विभक्ति कर्ता इत्यस्य किं भवति? कर्तारौ कर्तारः प्रथमा विभक्त्यां, तस्य षष्ठी एकवचनं किं? कर्तुः। यथा पिता पितुः, पिता पितरौ पितरः,
पितरं पितरो पितरः तथा अग्रे गत्वा षष्ठी एकवचनरूपं पितुः कर्ता कर्तुः किमर्थम् अत्र तृकारान्त ऋकारान्तपदमिति यथा पिता इति कर्म इत्यस्य षष्ठी किम् this is not our main topic but just since we use these terms quite often कर्म इत्यस्य कर्म इति कीदृशं पदं नपुंसकलिङ्गपदं वा पुल्लिङ्गपदं स्त्रीलिङ्गपदं पुल्लिङ्ग् विसर्गः अस्ति वा अत्र प्रायः नास्ति खलु कर्म कर्मणि कर्माणि भगवद्गीतायां कर्माणि आगच्छन्ति बहुवारं नपुंसकलिङ्ग धर्मः इति पुल्लिङ्गपदं धर्मः धर्माः तत्र उदाहरणार्थम् एतादृशमेव अन्यत् पदम् अस्ति तत्र भ्रमः मा भवतु धर्मः तत्र अन्ते विसर्गः रामः तावदेव धर्मः धर्मौ धर्माः किन्तु कर्म अत्र अन्ते विसर्गः कुत्रापि नास्ति अस्य रूपाणि कर्म कर्मणि कर्माणि तर्हि अन्ते नकारः अस्ति कर्मन् इति प्रातिपदिकं कर्मन् तस्य षष्ठीविभक्तिरूपं कर्मणः कर्मणः षष्ठी एकवचनरूपं स्पष्टं तर्हि बालकः ग्रन्थं पठति इति कर्तरी प्रयोगः तत्र प्राधान्यं कस्य कर्तुः अत्र कर्ता कः बालकः बालकेन ग्रन्थः पठ्यते इत्यत्र प्राधान्यं कस्य कर्मस्य इति न वदामः कर्मणः कर्मणः प्राधान्यं कर्मः इति यदि अकारान्त स्त्री पुल्लिङ्गपदम् अस्ति चेत् कर्मस्य इति भवति यथा धर्मस्य तत्र न कोऽपि दोषः धर्मः धर्मस्य कर्म कर्मणः कर्मणः प्राधान्यं तर्हि अत्र प्राधान्यं कर्मणः तस्य प्रथमा विभक्तिः अत्र ग्रन्थः बालकः ग्रन्थं पठति अत्र कति ग्रन्थाः सन्ति एकमेव एकः एव ग्रन्थः यदि बालकः बहून् ग्रन्थान् पठति तर्हि किं भवति वाक्यं वदतु शिरीष महोदय वदतु बालकः ग्रन्थाः पठति किं वदामः ग्रन्थाः पठति पठति वा पठन्ति पठति एव पठति यूनानिमस् बालकः एव पठति एकमेव बालकः एकः उत्तमं क्रियापदं कर्त्रानुगुणं चलति खलु कर्त्रानुसारं बालकः पठति अत्र ग्रन्थः इति लिखितवान् किं वदामः ग्रन्थान् इति वा कर्मपद तर्हि ग्रन्थः इति लिखामि चेत् ग्रन्थाः पठति वा बालकः पठति वयं न जानीमः तर्हि अत्र किं भवति द्वितीया विभक्ति उत्तमं ग्रन्थान् पठति तर्हि अत्र प्राधान्यं बालकस्य कर्तुः बालकः प्रथमाविभक्त्यां कर्मपदं ग्रन्थाः तस्य द्वितीया विभक्ति बहुवचनरूपं ग्रन्थान् पठति स्पष्टं कर्मणि प्रयोगे किं भवेत् अत्र प्राधान्यं कर्मणः तर्हि अत्र ग्रन्थान् इत्यस्य स्थाने किं भवतु ग्रन्थाः उत्तमं ग्रन्थाः अन्तिमे आकारः अस्ति खलु तस्य उच्चारणं ग्रन्थाः न तु ग्रन्थाः ग्रन्थाः रामः रामो रामाः तर्हि ग्रन्थाः तर्हि अत्र ग्रन्थाः इत्यस्य प्राधान्यम् अत्र क्रियापदं कर्मानुगुणं चलति किमर्थम् अयं प्रयोगः कर्मणि प्रयोगः कर्मणः यद्वचनं कर्मणः लिङ्गानुसारं तु नास्ति पुरुषस्य विषये भवितुमर्हति तस्य चिन्ता इदानीमेव मास्तु तर्हि कर्मणः वचनानुगुणं क्रियापदस्य परिवर्तनम् इत्येव चिन्तयन्तु इदानीं
तर्हि अत्र ग्रन्थाः, अत्र किं भवेत्? पठ्यन्ते। पठ्यन्ते, उत्तमं, पठ्यन्ते। तर्हि एतद्रूपं कीदृशमस्ति? यथा अस्माभिः सामान्यतया सः वन्दते इति पठितं खलु अस्माभिः। वन्दते इत्युक्ते किम्? सः मातरं, सत्यं, मातरं वन्दते इति वाक्यम्। अत्र इति सुलभं वाक्यमेव। अत्र दोषः अस्ति वा किमपि? नास्ति खलु। सः वन्दते, कं वन्दते, कां वन्दते? मातरं वन्दते। अत्र एतद्रूपं कर्मणि अस्ति वा कर्तरि अस्ति? कर्तरि। कर्तरि एव। वन्दधातुः आत्मनेपदी, तस्मात् कारणात् तस्य रूपं वन्दते, किन्तु प्रयोगः तु कर्तरि प्रयोगः इति स्पष्टं। हाँ, अत्र किं जातं? यदि पूर्वस्य उदाहरणम् एव दर्शयामि, just to avoid further confusion, because this is an important point where there could be some confusion. अत्र किं भवति? अयं प्रयोगः कर्मणि प्रयोगः। अत्रापि अन्ते ते इति दृश्यते, अत्रापि अन्ते ते इति दृश्यते। रूपे सादृश्यम् अस्ति खलु। अत्र अनयोः रूपयोः सादृश्यम्। There is similarity in the form between these two. स्पष्टं? किन्तु अयं प्रयोगः कर्तरि प्रयोगः केवलं वन्दधातुः आत्मनेपदी धातुः इत्यस्मात् कारणात् अत्र अन्ते एकारः। अत्र अयं प्रयोगः कर्मणि प्रयोगः। कर्मणि प्रयोगे अन्ते सर्वत्र एकारः एव अस्ति, लट्लकार एकवचने। पठ्यते, अत्र पठ्यति इति न भवितुमर्हति। पठ्यति इति दोषाय। पठ्यति मा भवतु, अत्यत्र दोषः। स्पष्टं? कर्मणि प्रयोगे पठ्यते एव भवति। वन्दते इत्यस्य किं भवेत्? आत्मनेपदी अस्ति तत्कारणम्। अत्र कर्मपदं किं? मातरं खलु। मातरं। तर्हि मातरम् इत्यस्य स्थाने किं भवेत्? माता। यथा ग्रन्थ इत्यस्य स्थाने ग्रन्थ इति भवति खलु। I'll remove this also because this is a little important point. So let's just take these two examples. अत्र किं जातं? ग्रन्थम् इत्यस्य स्थाने प्रथमं वाक्यं कर्तरि प्रयोगे वयं जानीमः। द्वितीयवाक्ये कर्मणि प्रयोगः। अत्र ग्रन्थम् इत्यस्य ग्रन्थः, पठति इत्यस्य स्थाने पठ्यते इति कृतम् अस्माभिः। बालकः इत्यस्य स्थाने बालकेन। कर्मणि प्रयोगे कर्तरि प्रयोगे यः कर्ता तस्य तृतीया विभक्तिः जाता। स्पष्टं? कर्तरि प्रयोगे यः कर्ता आसीत् तस्य कर्मणि प्रयोगे तृतीया विभक्तिः जाता। स्पष्टं वा? कर्तरि प्रयोगे यत् कर्म आसीत् तस्य कर्मणि प्रयोगे प्रथमा विभक्तिः जाता। क्रियापदस्य किम् अभवत्? पठति इत्यस्य स्थाने पठ्यते इति अभवत्। अन्ते अत्र पठ्यति एव भवति, पठ्यति इति न भवति। पठ्यते एव भवति, क्षम्यतां, पठ्यते एव भवति, पठ्यति इति न भवति। अत्र किं? मातरम् इत्यस्य स्थाने किं भवतु कर्मणि प्रयोगे? माता। सः इत्यस्य स्थाने किं? तेन। उत्तमं, तेन माता। धातुः कः? वन्द धातुः, तदनन्तरं यकारः, तदनन्तरम् एकारः, वन्द्यते। स्पष्टं? तर्हि अत्र वन्द्यते, पठ्यते, कर्मणि प्रयोगे अन्ते एकारः। एतानि रूपाणि आत्मनेपदरूपाणि यानि अस्माभिः पठितानि तादृशं दृश्यन्ते इति विषयः। इस् द टॉपिक क्लियर? कर्तरि प्रयोगे आत्मनेपदधातूनां यथा रूपं भवन्ति तथा एव सर्वेषां धातूनाम्, आत्मनेपदधातुः भवतु परस्मैपदी वा भवतु, सर्वेषां धातूनां कर्मणि प्रयोगरूपाणि यथा कर्तरि प्रयोगे आत्मनेपदधातूनां रूपाणि तादृशम् एव भवन्ति इत्येव विषयः। तस्मात् किं भवति?
वन्दते इत्यस्य रूपाणि कथं भवति? यदि सः मातरं वन्दते, सः इत्यस्य स्थाने अहं वदामि तौ इति चिन्तयतु। तौ भ्रातरौ, देयर आर् टु ब्रदर्स्, एका एव माता, किं भवति अत्र? मातरं, माता तु एकमेव खलु? मातरं अत्र किं भवति? वन्देते। वन्देते हा, वन्दते, वन्देते, वन्दन्ते. If this is slightly forgotten, let's say Lagar. vandata. Vandate, vandete, vandante. वन्दन्ते हा, वन्दते, वन्देते, वन्दन्ते, एतावद्रूपाणि भवन्ति खलु लट् लकारे। तर्हि अत्र किं भवति? तौ भ्रातरौ मातरं वन्देते। यदि तत्र बहवः सन्ति पाण्डवाः, ते किं कुर्वन्ति? मातरं वन्दन्ते. वन्दन्ते वन्दन्ते। स्पष्टम्? एकवचनं, द्विवचनं, बहुवचनं, कर्तरी प्रयोग एव। कर्तरि. अत्र किं भवति? बालकः यदि बालको भवति चेत् बालको ग्रन्थं एकमेव ग्रन्थम् इति चिन्तयतु। बालकौ बालको ग्रन्थं ग्रन्थं पठेते पठति पठतः पठतः पठति पठतः पठन्ति. पठन्ति. I think once we study a further topic, you have to recap the previous simple topics. The basic one we forgot. In Marathi, there is a proverb. Maybe Parag Mahoday might remember. Parag Mahoday, पुढचे पाठ मागचे सपाट. मागचे सपाट. Can you say it fully? पुढचे पाठ मागचे सपाट means मागचे सपाट. सपाट means flat. Anita is laughing. She understood the Marathi. I did not understand. Oh, she's there. Okay. अस्तु. तर्हि बालको बहुवचने किं भवति? बालकाः ग्रन्थं पठन्ति. पठन्ति इति स्पष्टं. तर्हि अत्र रूपपरिवर्तनं कथं भवति? पठति पठतः पठन्ति, वन्दते वन्देते वन्दन्ते खलु. अत्र कर्मणि प्रयोगे किं किं भवेत्? ग्रन्थम् इत्यस्य स्थाने ग्रन्थः पठ्यते. एतत् स्पष्टं. द्विवचने किं भवतु? बालकाभ्याम्. अत्र प्रथमं ग्रन्थः इत्यस्य किं? ग्रन्थ एव. किमर्थं नास्ति? किमर्थं? तत्र कर्मणः यद्रूपं तावदेव. अन्ते किं भवति अत्र? बालकाभ्याम्. क्रियापदं किं? पठ्येते. पठ्यते एव. पठ्यते. पठ्यते एव. किमर्थं पठ्यते? ग्रन्थः पठ्यते. ग्रन्थः. काभ्यां पठ्यते? बालकाभ्याम्. बालकाभ्यां ग्रन्थः पठ्यते. स्पष्टम्? अत्र किं भवतु? तृतीयवाक्ये अत्रापि ग्रन्थः एव पठ्यते, किन्तु कैः पठ्यते? बालकैः. खिचडी भवतु. अनेकाः बालकाः ग्रन्थः एकमेव ग्रन्थः पठन्ति. रामायणं चिन्तयन्तु. एकमेव रामायणम्. अस्तु. अत्र किं भवति? सः मातरं वन्दते, तेन माता वन्द्यते. अत्र सर्वत्र माता एव वन्द्यते. अत्रापि माता एव वन्द्यते, किन्तु तौ इत्यस्य स्थाने ताभ्याम्. अत्र तैः. तावदेव. स्पष्टं? यदि अत्र ग्रन्थ इत्यस्य स्थाने अहं किं करोमि इति चिन्तयतु. बालकः एकमेव अस्ति. बालकः ग्रन्थौ किं करोति? पठति. तर्हि तस्य किं भवितुमर्हति? अत्र एकसमये
अत्र रूपभेदं किं भवितुमर्हति चिन्तयतु एकवारं। ग्रन्थो इत्यस्य स्थाने किम् इत्यत्र द्वितीयविभक्तिरूपम्। ग्रन्थो बालकः ग्रन्थो पठति इत्यत्र ग्रन्थो इति द्वितीयविभक्ति, प्रथमा विभक्ति द्वितीया विभक्ति द्विवचने समानं रूपं खलु। एतत् स्पष्टं वा? तर्हि अत्र किं भवेत्? ग्रन्थो इत्यस्य स्थाने प्रथमविभक्तिरूपं किं तस्य? ग्रन्थो एव, टिक् नास्ति तत्र। तर्हि ग्रन्थो, तर्हि अत्र क्रियापदस्य किम्? उत्तमं, पठ्येते। तर्हि केन पठ्यते? पठ्येते एकमेव बालकः खलु? एकमेव बालकः खलु अत्र, बालकः बालकेन। तर्हि यदि अत्र बालकः बहवः ग्रन्थाः पठति चेत् तर्हि किम्? बालकः ग्रन्थान् पठति खलु। अस्माभिः दृष्टं पूर्वम्। अत्र कर्मणि किं भवति? ग्रन्थान् इत्यस्य स्थाने ग्रन्थाः, पठति इत्यस्य स्थाने किं भवति? पठ्यन्ते। उत्तमम् उत्तमं। बालकः इत्यस्य स्थाने बालकेन। स्पष्टं? तथैव अत्रापि तेन माता इत्यस्य भवन्तः चिन्तयितुं शक्नुवन्ति। इदानीं सः मातरं वन्दते, सः यदि मातरद्वयम् अस्ति चेत् किं भवति? सः मातरौ वन्दते एव। एकमेव उदाहरणं दर्शयामि, तदनन्तरं स्थगयामः। तदनन्तरं सः एव किं करोति? सः मातरः। तैः माता वन्दयन्ते और वन्दयते। एक निमिषं। वन्दते वदते नास्ति, वन्दते इति वाक्यत्रयं साधु एव वा? सः मातरं वन्दते, सः मातरौ वन्दते, सः मातरः वन्दते। माता इत्यस्य द्वितीयविभक्ति बहुवचनरूपं किम्? मातृः प्रायः, क्षम्यतां, मातृः। I'm having trouble with this. I should have figured this out before I joined. Here, dirghakarah, matruhu vandate. Okay. So here, imagine one more loop and visarga, just for the sake of our time. Clear, right? Matruhu vandate. Dvitiya vibhakti, bahuvachana rupam. स्पष्टं वा? स्पष्टं। तर्हि अत्र किं? तेन माता वन्द्यते। अत्र किं भवेत्? तेन एव माता। अत्र माता इत्यस्य स्थाने किं भवेत्? मातरौ। अत्र किं? वन्द्येते खलु। वन्द्यते वन्द्येते। किमर्थं? मातरौ वन्द्येते। अत्र किं? तेन एव बहवः मातरः। अत्र किं भवति? मातरः अत्र वन्द्यन्ते। स्पष्टं? तर्हि पठ्यते पठ्येते पठ्यन्ते, वन्द्यते वन्द्येते वन्द्यन्ते इति कर्मणि प्रयोगे। तर्हि कर्मणि प्रयोगे यानि रूपाणि सन्ति तानि रूपाणि कर्तरि प्रयोगे आत्मनि पदे धातूनां यथा रूपाणि भवन्ति तथा चलन्ति इति विषयः। So that shouldn't be confused. Clear? Yeah, so Patati, so when you go to that page 112 on Sabdamanjari, so Patati, the Lat Lakara, for Karmani Prayoga, you use the Atmanepadi endings. So these endings, you use Atmanepadi Rupam for Karmani. Atmanepadi endings. So Patati, instead of looking at the Parasmapadi, you look at the Atmanepadi and then put those endings. Correct. For Karmani Prayoga, you only look at this column. Whether the Dhatu is Parasmaya or Atmani doesn't matter. When it comes to Karmani Prayoga, you look only these forms. That is the essence of it. And then the Yakara comes in between, so that part is simple. Astu? Astu. तर्हि अत्र
प्रश्नः नास्ति चेत् अस्य पठनं करोतु इदानीम् I think what the chapter is very simple. We can discuss in detail if we need to go through it again. We'll read it again. But chapter 20 विंशतितमः अध्यायस्य ये तत्र ये अभ्यासाः सन्ति गृहपाठरूपेण कुर्वन्तु। स्थगयामः अत्र। तर्हि अन्तिमां प्रार्थनां करोतु कोऽपि। करोमि। करोतु। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। हरि ओम नमः सर्वेभ्यः। धन्यवादाः। पुनर्मिलामः। धन्यवादः। धन्यवादः महोदय। धन्यवादः। हरि ओम्। हरि ओम्। हरि ओम्।